38வது दशकं श्रीकृष्णजननं मोक्षाब्धिराहम् आनन्दरूपभगवन्नयि देवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीक्ष्यमाणै कान्तिव्रजैरिव कनाकनमण्डलैत्याम् आवृण्वती विरुरुचे किल वर्षवेला आसासु शीतलतरासु भयोदतोयैः आसासीत्ताप्ति विवसेषु च सज्जनेषु नैसाकरोदयविदौ निशिमध्यमायां क्लेशाभहस्त्रिजगतां त्वमिहा विरासि तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्म्यं कलशोभिकौस्तुभं पीताम्बरं सान्द्रभयोदसौवकं महार्हवैडूर्यकिरीटकुण्डलद्विषा परिष्वक्तसहस्रकुण्डल उत्तामकाञ्चङ्कतकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत बालस्वसाभिवपुषा ततोऽत्र विभूतिः उद्यत्किरीटकटकाङ्कतहारपासा शङ्कारिपारिजकता परिभासितेन मेकासितेन परिलेसितसूतिकेः वक्षस्थली सुखनिलीन विलासी लक्ष्मी मन्दाक्षलक्षितकटाक्षविमोक्षभेदैः तन्मन्दिरस्य कलस्कंसकृतामलक्ष्मीम् उन्मार्जयन्निव विरेचितवासुदेव सौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुर्दीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पपुलकोत्कमकत्कदात्रः दुष्टावदृष्टिमकरन्दरसम्भवन्तं देवप्रसीद परपूरुषतापवल्ली निर्लूनीतात्र समनेत्रकलाविलासन् केतान पाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन शिरं नुदो भूः मात्रा च नेत्रसलिलास्धृतगात्रवल्या सोऽस्त्रैरभिष्टुतगुणः करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्य ताभ्यां मातुर्गिरा ददितमानुषबालवेषं त्वत्प्रेरितस्ततनु नन्दतनूजयते व्यत्यासमारचरयितुम् सहि सूरसूनुः त्वां हस्तियोरदितचित्तविदर्यामार्यैः अम्बोरुहस्तकलहंस किशोररम्यं जाता तथा पशुपसत्मनि निद्राविमूर्तितं मदादृत पौरलोकं त्वत्प्रेरणात् किमवचित्रमदयमचेतनैर्यत् द्वारैः स्वयं व्यकटी सङ्कटितैः सुकाटं शेषेण पूरिपणवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् सकलु धन्यतमप्रतस्ते सोऽयं त्वमीश मम नाशय रोगवेगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।